न त्वेवाहं जातु नासम् न त्वेवाहं जातु नासं न त्वेवाहं जातु नासं न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न त्वन्नेमे जनाधिपाः न त्वन्नेमे जनाधिपाः न त्वन्नेमे जनाधिपाः न त्वेवाहं जातु नासम् न त्वन्नेमे जनाधिपाः न त्वेवाहं जातु नासं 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 न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः न चैव न भविष्यामः न चैव न भविष्यामः न चैव न भविष्यामः सर्वे वयमतः परम् सर्वे वयमतः परम् सर्वे वयमतः परम् सर्वे वयमतः परम् न चैव न भविष्यामः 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 सर्वे वयमतः परम् न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्